अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदान्तदीपे द्वितीयाध्यायस्य प्रथमपादे चतुर्थमधिकरणम् अधिकरणस्य अनुवर्तनभागः। स्वपक्षदोषाच्च तर्काप्रतिष्ठानादपि अन्यथानुमेयमिति चेदेवमप्यनिर्मोक्षप्रसङ्गः इति सूत्रत्रयम् विलक्षणत्वाधिकरणस्य। ब्रह्मकारणवादः सिद्धान्तसम्मतः तदेव आश्रयणीयम्। यदि प्रधानकारणवादः सांख्यसम्मतः अंगीक्रियते तदानीं तद्वादे तत्पक्षे स्वस्य पक्षे पूर्वपक्षिणः स्वकीये पक्षे तंत्रसम्मत प्रधानकारणवाद पक्षे दोषश्च दोषादपि हेतोः सः न आश्रयणीयः तत्परित्यज्य ब्रह्मकारणवादः एव समाश्रयणीयः इति अस्मिन् सूत्रे उपपादयति। प्रधानकारणवादे कथं दोषः इति चेत् निर्विकारस्य चिन्मात्रस्य पुरुषस्य प्रकृतिसन्निधान तद्धर्माध्यासमूला जगत्प्रवृत्तिः अभ्युपगम्यते। तन्त्रे प्रकृतिः कर्त्री पुरुषस्तु पुष्करपलाशवन् निर्लेपः इत्येवं रूपेण प्रतिपाद्यते। स च पुरुषः चिन्मात्रः। तस्य प्रकृतिसम्बन्धेन प्रकृतिधर्म अध्यासेनैव जगति प्रवृत्तिः इत्युच्यते। एवञ्च चिन्मात्रोऽपि अयं पुरुषः स्वतः कुत्रापि न प्रवर्तते, प्रकृतिधर्म अध्यासेनैव प्रवर्तते इत्येवं रूपेण अभ्युपगम्यते। प्रकृतिसद्भावमात्रेणैव पुरुषस्य प्रवृत्तिः इत्येवं रूपेण अंगीकारात् प्रकृति सद्भावः सर्वदा तु भवत्येव। प्रकृतिः नष्टा न भवति, सा तु नित्या प्रकृतिः। प्रधानं भूतसूक्ष्मरूपेणापि सा प्रकृतिः भवत्येव। यदि सर्वदा सा प्रकृतिः अपि भवति, पुरुषः अपि वर्तते, तर्हि पुरुषस्य प्रकृतिसम्बन्धेन सर्वदा जगत्प्रवृत्तिः इत्येव स्यात्। सर्वदा जगत्प्रवृत्तिः इति चेत् मुक्तः इत्येवं रूपेण न भवत्येव। यदि मुक्तः इत्येवं रूपेण उच्यते तत्तादृशस्य मुक्तस्यापि प्रकृतिसद्भावमात्रेणैव जगत्प्रवृत्तिः सतता भवत्येव। मुक्तस्यापि जगत्प्रवृत्ति संभवः। अतः स्पष्टयन्ति तत्र प्रकृतिसद्भावमात्रे प्रकृतेः सम्बन्धमात्रेण सद्भावमात्रेणैव अस्य प्रवृत्तिः इत्युच्यते। सद्भावमात्रेणैव प्रवृत्तिः इत्येतत् प्रकृतिः तु भवत्येव। तर्हि मुक्तस्यापि प्रकृतिसद्भावेन प्रवृत्तिः इति स्यात्। मुक्तस्य प्रवृत्तिः जगत्प्रवृत्तिः इति चेत् मुक्तः इति न स्यात्। अतः स्पष्टयन्ति अत्र
प्रकृति सद्भाव मात्रे तत्र प्रकृति सद्भाव मात्रे सन्निधाने सति मुक्तस्यापि तद्धर्म अध्यास प्रसंगः यदा च प्रकृति धर्म अध्यास प्रसंगः तदानीं मुक्तोऽपि जगति प्रवर्तते इति स्यात्। विकार विशेषे सति सन्निधाने कृत्स्नस्य विकारस्य अध्यासपूर्वकत्वात् न अध्यासस्य विकारो हेतुः विरुद्धार्थाभिधानात् असामञ्जस्य दोषः। कृत्स्नस्य विकारः सर्वोऽपि विकारः प्रकृति धर्म अध्यासेन भवति। प्रकृति धर्म अध्यासेन इति चेत् अध्यासपूर्वकः एव तत्र प्रकृति जगत् प्रवृत्तिः इत्यपि स्यात्। अध्यासपूर्वकः एव जगत् प्रवृत्तिः इति चेत् प्रकृतेः अपि कारणत्वं नास्ति, अध्यासस्यैव कारणत्वम् इति स्यात्। प्रकृतिः प्रकृतेः सम्बन्धः प्रकृति धर्मस्य अध्यासः अनन्तरं जगत् प्रवृत्तिः। तदानीं जगत् प्रवृत्त्यर्थं पुरुषस्य जगत् प्रवृत्तौ किं कारणमिति चेत् प्रकृतिरपि कारणं न भवति, प्रकृति धर्म अध्यासस्यैव कारणत्वं। तदानीम् अध्यासः एव प्रवृत्तौ कारणं भवति। अध्यासस्य अध्यासपूर्वकत्वात् न अध्यासस्य विकारो हेतुः विरुद्धार्थाभिधानात्। अध्यासस्य कृते कः हेतुः इति चेत् अपरः अध्यासः एव वक्तव्यः, प्रकृतिसम्बन्धः इति न वक्तुं शक्यते। कुतः अध्यासपूर्वकः इति उक्तं? प्रकृतिः प्रकृतिसम्बन्धः प्रकृतिधर्म अध्यासः अध्यासात् जगत्प्रवृत्तिः, जगत्प्रवृत्तौ विकारः। तर्हि विकारस्य कृते को हेतुः इति चेत् अध्यासः हेतुः इत्यभूत्। यदि अध्यासः हेतुः इत्येवं रूपेण उच्यते तदानीं प्रकृतिः विकारस्य कारणं न भवति इति स्यात्, अध्यासः एव कारणं भवति इति स्यात्। एवमपि असामञ्जस्यमेव। अतः एकं तु कारणं प्रकृतिसन्निधानकृत तद्धर्माध्यासमूला जगत्प्रवृत्तिः इत्येवं रूपेण उक्तत्वात् मुक्तेऽपि मुक्तेऽपि जगत्प्रवृत्तिप्रसङ्गः भवति। मुक्तस्यापि प्रकृतिसन्निधानस्य सम्बन्धस्य तत्र विद्यमानत्वात्। द्वितीयम् अध्यासपूर्वकमेव तत् इत्येवं रूपेण उक्तत्वात् तदानीं न अध्यासस्य विकारो हेतुः, अध्यासः यो भवति सः अध्यासः कस्मात् भवति इति चेत् प्रकृतिसम्बन्धात् भवति इत्येव वक्तव्यं। तत्र पुनः अध्यासः नास्ति, विनैव अध्यासः अध्यासे अध्यासरूपो विकारो भवति इति विकारस्य कृते अध्यासः कारणम् इत्येतदपि अपगच्छति। न अध्यासस्य विकारो हेतुः इति स्वसिद्धान्त स्वपक्ष अनुसन्धान पुरस्सरं यत् उपपादनीयमासीत् तद्विरुद्धमेव अर्थं तत्र उपपादितं भवति। एवञ्च अध्यासस्यापि अध्यासस्य विकारः हेतुः न अध्यासस्य विकारो हेतुः, अध्यासस्य कृते विकारः हेतुर्भवति इत्येवं रूपेणापि वक्तुं न शक्यते इति विरुद्धार्थ अभिधानात् पुनः स्वपक्षे अपि समञ्जसता न भवति। नाम प्रकृतिकारणवादः स्वपक्षानुरोधेनापि योग्यो नास्ति, समञ्जसो नास्ति इत्यर्थः। विरुद्धार्थमेव उपपादयति इत्यायाति। यद्यपि पूर्वपक्षिणः प्रकृतिकारणवादिनः तान्त्रिकाः तन्त्रानुगुणं युक्तिमेव प्रधानरूपेण उपादाय युक्त्याधारितमेव अर्थानुसन्धानं कुर्वन्ति। अतः युक्त्या एव
प्रकृतेः एव कारणत्वम् उपपादयन्ति पुरुषस्तु तत्र पुष्करपलाशवन् निर्लिप्तः इत्येवं रूपेण उपपाद्य तदीयं कर्तृत्वमपि तिरस्कुर्वन्ति चेतनस्य। एवं प्रकृतिरेव कर्त्री इत्येवं रूपेण विद्यमानत्वात् चेतनः कर्ता एव न, अचेतने कर्तृत्वम् आगतम्। लोके कुत्रापि अचेतनः कर्तृरूपेण भवति इति तु नास्त्येव। एतत् सिद्धान्ते तत्तादृशं कर्तृत्वं लोके अपि सर्वथा स्वीकर्तुम् अयोग्यरूपेण विद्यमानं कर्तृत्वं येभिः उपपाद्यते तदपि तर्केण केवलं। तर्कः नाम युक्तिः, युक्तिविशेषः। युक्तिविशेषः प्रतिभामूलः। स्वीय नवनवोन्मेषशालिनी या प्रतिभा आयाति, बुद्धिमत्तायाः एकः अतिरेकविशेषः, तदाधारेणैव युक्तिः सिद्धा भवति। तद्युक्त्याधारेणैव अर्थः अत्र साध्यते। नाम श्रुत्याद्यपेक्षया अपि युक्तिः प्रमाणम् इत्येवं रूपेण भवति। तादृशयुक्त्या एव अनुमानस्य, अनुमानगम्यस्य, आनुमानिकस्य प्रकृतेः अपि कारणत्वं ते उपपादयन्ति। तत्तादृशरूपेणैव प्रकृतेः एव अवयवरूपेण विद्यमानस्य उपादानकारणत्वं नाम समवायकारणत्वम् इति पदान्तरेण उपपाद्य नैयायिकाः अपि ब्रुवन्ति। अतः युक्त्याधारितः सः पक्षः। तत्तादृशरूपेणैव तादृशं युक्त्याधारितम् उपादानकारणवादमेव ईश्वर अङ्गीकर्तारः अपि योगदर्शनकारः अङ्गीकुर्वन्ति। अतः योगदर्शनेपि ईश्वरम् अङ्गीकृत्यापि ईश्वरस्य निमित्तकारणत्वमात्रम् उपपादयन्ति। उपादानकारणत्वं तु प्रकृतेरेव। एवमेव नैयायिकाः अपि ईश्वरम् अङ्गीकृत्यापि ईश्वरस्य कुलालकुविन्दादिवत् निमित्तकारणत्वमेव ब्रुवन्ति। अतः अत्र स्पष्टयन्ति तर्क अप्रतिष्ठानादपि हेतोः अप्रतिष्ठितत्वात् न तत्पक्षसम्भवः। तत्पक्षसम्भवः न। तत्पक्ष नाम तन्त्रसिद्धपक्षसम्भवः न। तत्तन्त्रसिद्धपक्षः न सम्भवति। कुतः? तर्कस्य अप्रतिष्ठितत्वात्। कुतः? कपिलतन्त्रं तर्कमूलं। तर्कमूलत्वात् तर्कमूलं तन्त्रं सर्वमपि प्रतिष्ठितमेव न भवति। यद्यत् तर्कमूलं तत्तर्कमूलं तन्त्रमेव परस्परं युक्तिप्रत्युक्त्या, युक्त्यपेक्षया अतिशायितयुक्त्या, तदतिशायितयुक्त्या पुनः इत्येवं रूपेण परस्परं तत्तन्त्रमेव पराहतं भवति। अतः स्पष्टयन्ति शाक्यादि तर्कप्रतिहततया तर्कमूलत्वात् ये ये तर्कमूलाः तन्त्राः शाक्यादयः वर्तन्ते तेषां तन्त्राणां परस्तात् एतत् आघातितं भवति, प्रतिहतं भवति। अतः तर्कस्य अप्रतिष्ठितत्वात् तत्पक्षस्य कथमपि स्वीकारार्हता न भवति। अतः प्रधानकारणवादः तिरस्करणीयः, ब्रह्मकारणवादः एव समाश्रयणीयः।
इतः पूर्वं विद्यमानैः तर्कैः अप्रतिहतत्वं यथा सम्भवति तथा प्रधानकारणवादमनुमन्यामहे। अस्तु नाम इतः पूर्वं यद्यत् तन्त्रमासीत् तत्र कुत्रापि कथमपि उक्तं स्यात्, परन्तु इदानीम् अनुमानकारणवादमेव उपपाद्य तद्वारा नाम तर्कद्वारा एव तदुपपाद्य शाक्यादि यद्यत् तन्त्रं प्रतिहन्तुं नाम प्रत्युक्त्यादिकम् उक्तं तत्कृतेपि पुनः उत्कृष्टयुक्त्यादिकम् उपपाद्य तद्वारा अस्माकं पक्षं स्थापयामः, नाम अनुमानकारणवादं स्थापयामः, अनुमेयकारणवादं स्थापयामः, नाम प्रधानकारणवादमेव स्थापयामः। अतः अन्यथा अनुमेयमिदं नाम यद्यत् तर्कैः तस्य प्रतिहतिः अभूत् तद् भिन्नतर्केणैव एतस्य अनुमेयत्वं साधयामः इति चेत् एवमपि तस्मात् विनिर्मोक्षः नास्ति, नाम तर्कात् विनिर्मोक्षः नास्ति। एवमपि अनिर्मोक्षप्रसङ्गः तर्कात् कथमपि मुक्तिरेव न भवति। तथा प्रधानकारणवादम् अनुमन्यामहे इति चेत् तर्क अप्रतिष्ठानदोषात्, तर्क अप्रतिष्ठानादिति योऽयं दोषः पूर्वसूत्रे प्रोक्तः तत्तादृशदोषादेव इदानीम् अनुमेयवादं स्थापयामः चेदपि तद् अग्रे तिष्ठत्येव, स्थापितमेव भवति इति वक्तुं न शक्यते। कुतः इति चेत् स्पष्टयन्ति त्वदधिककुतर्ककुशलसद्भावसम्भवात्। यत्तर्कम् उपादाय अनुमेयवादः इदानीं समुपस्थापितः तत्तर्कस्य अधिकतर्कम् उपादाय तत्तादृशम् अनुमेयवादं पुनः खण्डयितुं शक्यते। यतोहि सः तर्कः युक्तिः प्रतिभामूलः। प्रतिभा तु यस्य कस्यापि अग्रे स्वकीय बुद्धिशक्त्याधारेण इतोपि अतिशायितरूपेण कार्यं कारयति, प्रबलयुक्त्यादिकमपि आनयति। तत्तादृशप्रबलयुक्त्या पूर्वतनं मतं पूर्वतनम् उपपादितं तत् परास्तमेव भवति। अतः तर्काधारितं किमपि प्रतिष्ठितमेव न भवितुमर्हति। अतः अन्यथा अनुमेयम् इत्येवं रूपेण उच्यते चेदपि तादृश तर्कात् साधितः पक्षः स्थिरः भवति इति वक्तुं न शक्यते। तर्काद् विमुक्तिः एव न भवति। अतिशायितस्य अन्यस्यापि तर्कस्य सद्भावसम्भवात् इत्यर्थः। अतः त्वदधिक कुतर्ककुशलस्य सद्भावसम्भवात् सोऽपि न भवितुमर्हति। अतः यद् श्रुत्युक्तः प्रधानकारणवादः एव अस्माभिः अङ्गीकार्यम्। जगदपेक्षया यत् इदं विलक्षणं परं ब्रह्म वर्तते तस्यैव जगत्कारणत्वम् इत्यर्थः। तत्र सालक्षण्यम् अपेक्षितम् इत्यपि नियमो नास्ति। विलक्षणयोः अपि कार्यकारणभावसम्भवात् जगदपेक्षया चिदचित्तत्व चिदचिन्मिश्र जगदपेक्षया सर्वथा विलक्षणं परं ब्रह्म अखिलहेय प्रत्यनीकं समस्तकल्याणगुणाकरं च सर्वज्ञं सत्यसङ्कल्पं च परं ब्रह्म। तत्तादृशस्य जगतः अज्ञस्य दोषपूरितस्य विकारास्पदस्य कारणं भवितुमर्हत्येव। अतः ब्रह्मकारणवादः एव साधीयः। प्रधानकारणवादः कथमपि योग्यः न भवितुमर्हति। न विलक्षणत्वादस्य तथात्वं च शब्दात् अभिमानिव्यपदेशस्तु विशेषानुगतिभ्यां दृश्यते तु
असदिति चेन्न प्रतिषेधमात्रत्वात् अपीतौ तद्वत् प्रसंगादसमञ्जसं न तु दृष्टान्तभावात् स्वपक्षदोषाच्च तर्काप्रतिष्ठानादपि अन्यथानुमेयमिति चेदेवमप्यनिर्मोक्षप्रसङ्गः इति विलक्षणत्वाधिकरणं सम्पूर्णम्। अथ शिष्टापरिग्रहाधिकरणम्। एतेन शिष्टापरिग्रहा अपि व्याख्याताः। न परिगृह्यन्ते वैदिकैः इति अपरिग्रहाः। शिष्टाश्च ते अपरिग्रहाश्च शिष्टापरिग्रहाः। एतेन तर्काप्रतिष्ठानलक्षणकपिलस्मृतिनिरसनहेतुनाः परिशिष्टाः कणभक्षाक्षपादभिक्षुपक्षाः कणभक्षादिस्मृतयोऽपि निरस्ता व्याख्याताः। परमाणुकारणवादः सर्वसम्मत इति न तेषां तर्कस्य अप्रतिष्ठितत्वम् इत्यधिका शङ्का। तर्कमूलत्वाविशेषात् परमाणूनां शून्यत्वात् द्रव्यत्वादिविवादाच्च तर्कस्य अप्रतिष्ठितत्वमेवेति परिहारः। एतेन नाम तन्त्रसिद्धस्य सांख्यसम्मतस्य एतत्पक्षस्य कापिलस्य निरसनेन अपरिग्रहा अपि वैदिकैः परिगृहीतुम् अशक्याः। न परिग्रहाः अपरिग्रहाः कैः वैदिकैः। वैदिकैः गृहीतुम् अयोग्याः के शिष्टाः अन्येपि। वैदिकैः परिगृहीतुम् अयोग्याः पक्षाः तन्मध्ये योगदर्शनमपि आयाति कापिलपक्षमपि आयाति। तद्विना अन्ये ये केचन युक्तिप्रधानाः शाक्यादयः वर्तन्ते। शाक्यस्तु पूर्वमेव आगतः भाष्ये उक्तः, तथापि तद्भिन्नाः अपि कणभक्षाक्षपादभिक्षुपक्षाः। कणभक्षपक्षः कणादपक्षः कणान् अस्ति इति कणादः कणः इत्यनेनैव परमाणोः एव कारणत्वं ब्रवीति सः। नाम जगदिदं ब्रह्मकारणं न, जगदिदं परमाणुकारणम् इत्येवं रूपेण उपपादयति। तदपि युक्त्या उपपादयति। परमाणुद्वयं तद्योगेन द्व्यणुकं जायते, द्व्यणुकत्रयं तद्योगेन त्रणुकं जायते, त्र्यणुकचतुष्टयं तद्योगेन चतुरणुकं जायते, चतुरणुकपञ्चकेन पञ्चाणुकं पञ्चाणुकषष्ठेन पंचाणुकेन षडणुकं जायते इत्येवं रूपेण महा अवयवसिद्धिः इत्येवं रूपेण ते उपपादयन्ति कणभक्ष पक्षे विद्यमानाः काणादाः। तत्रापि गौतमाः एवं एते इति उभावपि तत्र परमाणुद्वये पाकः जायते। पाको नाम कश्चन विलक्षण तेजस्संयोगः। तत्तादृश तेजस्संयोगेनैव तत् युक्तं भवति। तत् कुत्र पाकः इति चेत् केचन वदन्ति परमाणुपाकः पीलौपाकः इति, अन्ये केचन वदन्ति पीठरेऽपि पाकः इत्येवं रूपेण वदन्ति। परमाणुद्वये पाकोऽपि भवति, नाम परमाणुष्वपि पाको भवति, परमाणुसमुदिते पीठरे अपि पाको भवति। तत्सर्वं कथमुपपादयन्ति? युक्त्या उपपादयन्ति। कथं युक्त्या उपपादयन्ति? तत्र युक्त्यादिकं स्वीकृत्य आयान्ति। पश्यन्तु, आम्रफलं वर्तते, तत्फले वर्णसमावेशः भवति, रससमावेशः भवति, एवञ्च गन्धसमावेशः भवति, एवमेव स्पर्शसमावेशोऽपि भवति, चतुर्णामपि परिणामः भवति। तत्र पाकादेव भवति, तेजस्संयोगादेव भवति। स च तेजस्संयोगः पिठराद्भवति, पिठरेऽपि भवति इति केचन परमाणुद्वये प्रथमं पाकात्
वर्णविकारः भवति स च वर्णविकारः द्व्यणुके त्र्यणुके पञ्चाणुके इति महा अवयवे विकारं प्राप्नोति इति युक्त्या उपपादयन्ति तृणपुञ्ज निक्षिप्ते आम्रे यथा पाकेन पाकवशात् एतत् चतुष्टयमपि परिणतं भवति पश्यन्तु इत्यादिना युक्त्या अत्यन्तं मोहकरूपेण अपि उपपादयन्ति इमे अतः तत्तादृशः योऽयं पक्षः वर्तते शिष्टाः पक्षाः ते पक्षाः अपरिग्रहाः पक्षाः वैदिकैः अपरिग्रहाः पक्षाः वैदिकैः इति न परिगृह्यन्ते वैदिकैः इति अपरिग्रहाः शिष्टाश्च अवशिष्टाश्च वैदिकैः अपरिगृह्यमानाः ये पक्षाः शिष्टाः अवशिष्टाः वर्तन्ते ते सर्वेपि तर्क अप्रतिष्ठानलक्षण कपिल स्मृति निरसन हेतुना नाम तर्क अप्रतिष्ठान आत्मक एक हेतुः तर्काप्रतिष्ठितत्वमिति तद् हेतुना एव हाँ टेबल के ऊपर रखा है 5-5 दोनों हाँ टेबल के ऊपर ये 5-5 10 रखा है कपिल स्मृति निरसन हेतुना एव परिशिष्टाः अपि इमे पक्षाः नाम कणभक्षादि स्मृतिपक्षाः ते ताः अपि स्मृतयः एव खलु ताः अपि निरस्ताः व्याख्याताः कुतः इति तदुपपादयन्ति परमाणुकारणवादः सर्वसम्मतः इति न तेषां तर्क सर्वसम्मतः परन्तु तेषां तु तर्कस्य अप्रतिष्ठितत्वम् इति विद्यमानत्वात् परमाणु पूर्वं तु परमाणुकारणवादः न स्वीकृतः अतः अत्र एते अपरिग्रहाः शिष्टाः पूर्वं परमाणुकारणवादः नासीत् प्रधानकारणवादः आसीत् इदानीं प्रधानशब्देन नोच्यते परमाणुकारणवाद परमाणुकारणरूपेण एतैः उच्यते तत्तादृशः अपि पक्षः पूर्वतनात् न निरस्तः इति कृत्वा पृथग्रूपेण अत्र शिष्टापरिग्रहाः अपि व्याख्याताः इत्याकारकसूत्रेण बादरायणः व्यासः महर्षिः पूर्णरूपेण तत् निरस्य वेदान्तोदितं ब्रह्मकारणवादम् अत्र दृढयति तर्कमूलत्व अविशेषात् परमाणूनां शून्यत्वात् द्रव्यत्वादि विवादाच्च परमाणुः इत्येवं रूपेण उच्यते परमाणुः कः इति चेत् तस्य षष्ठतमो भागः परमाणुः प्रकीर्त्यते इत्युच्यते स च षष्ठतमः भागः किं गृह्यते केन इन्द्रियेण गृहीतुं शक्यते कथमपि न द्व्यणुकं द्व्यणुकादग्रे त्र्यणुकमेव कदाचित् सूक्ष्मातिसूक्ष्म इन्द्रियेण अवलोकयितुं शक्यते यन्त्रादिसहयोगेन परमाणुस्तु कथमपि न एटम् इत्येवं रूपेण उच्यमानमपि अणुत्रयेणैव विशिष्टम् इत्येव खलु विज्ञानमपि उपपादयति अतः त्र्यणुकस्यैव ग्रहणं परमाणुः अस्ति वा इति चेत् तत्किमपि नास्ति ग्रहीतुं न शक्यते शून्यं तत् परमाणुः इत्याकारकं किमिति चेत् शून्यं कथं गृह्यते इति चेत् कार्यानुमेय महा अवयवद्रव्यं वर्तते तदाधारेण तदपि अस्ति इत्येवं रूपेण साधनीयम् तस्य द्रव्यत्वमस्ति वा न वा इत्यत्रापि विवादः किं द्रव्यं तत् परमाणुः पृथिवीद्रव्यं वा जलद्रव्यं वा तेजोद्रव्यं वा किम् इति चेत् सर्वं समानमेव पृथिवीपरमाणुः जलपरमाणुः तेजःपरमाणुः सर्वमपि समानमेव तत्र कुत्रापि एतत् पृथिवीद्रव्यं जलद्रव्यम् अथवा तेजोद्रव्यम् इत्येवं रूपेण विभज्य अवगन्तुमपि विवेकादिकमपि न भवितुमर्हति तत्तादृशं तत् द्रव्यत्वादि विवादाच्च तत्तादृशस्य तर्कस्य तस्य तैः उच्यमानस्य अप्रतिष्ठितत्वात् सम्यक् स्थातुम् अशक्यत्वात् तर्कमूलं किमपि तत्त्वं साधितमेव न भवति
साधितमिव तत्तत्काले भवति परन्तु तदनन्तरिक अधिकतर्कबलेन तत् परास्तमेव भवति अतः तस्य अप्रतिष्ठितत्वमेव अतः शब्दैकप्रमाणगम्यत्वेन रूपेण यत् निरतिशयहेयप्रत्यनीकस्य समस्तकल्याणगुणाकरस्य परमपुरुषस्य परमात्मनः ईश्वरस्य जगत्कारणत्वं वर्तते अभिन्ननिमित्तोपादानकारणत्वं वर्तते तत्तादृशमेव अङ्गीकर्तव्यम् अतः तद्भिन्नाः पक्षाः अपि सर्वे न ग्राह्याः एतेन शिष्टा अपरिग्रहा अपि व्याख्याताः इति शिष्टापरिग्रहाधिकरणम् श्रीमते रामानुजाय नमः। अथ भोक्त्रापत्यधिकरणम् भोक्त्रापत्तेः अविभागश्चेत् स्याल्लोकवत् इति एकसूत्रात्मकमिदमपि अधिकरणम्। सर्वात्मभूतस्य परस्य ब्रह्मणः स्वशरीरभूतात् जीवात् निरतिशयानन्दस्वभावतया यो विभागः उक्तः स किं विभागः सम्भवति उत न इति संशयः। न सम्भवति इति पूर्वः पक्षः। सर्वचिदचिद्वस्तु शरीरतया सशरीरत्वात् ब्रह्मणः सशरीरस्य च सुखदुःखयोः भोक्तृत्वापत्तेः तदापत्तिश्च न वै सशरीरस्य सतः प्रियाप्रिययोः अपहतिरस्ति अशरीरं वा वसन्तन्न प्रियाप्रिये स्पृशतः इति श्रुतेः। राद्धान्तस्तु स्यादेव विभागो जीवात् परस्य अकर्मवश्यतया न शरीरत्वप्रयुक्तः सुखदुःखयोगः अपितु शास्त्रवश्यतया तदतिवृत्तिकृतः। स एकधा भवति त्रिधा भवति चतुर्धा पञ्चधा इत्यादिना अवगतशरीरस्य मुक्तस्य सशरीरस्यापि अशास्त्रवश्यतया निरस्तनिखिलदुःखत्वदर्शनात् यथा लोके राजशासनवश्यानां शरीरिणां तच्छासनातिवृत्तिनिमित्तदुःखान्वयेऽपि राज्ञः सशरीरस्यापि प्रकारान्तरेण साधर्म्येऽपि स्वशासनावश्यतया न तदतिवृत्तिकृतदुःखान्वयः विभागः वैलक्षण्यं सूत्रमविव्याख्यातम्। भोक्त्रापत्तेः अविभागः स्यात् अविभागश्चेत् स्याल्लोकवत्। परमपुरुषः परमात्मा परं ब्रह्म तस्यैव शरीरमिदं चिदचिदात्मकं जगत् नाम चित्तत्वम् अचित्तत्वम् उभयमपि नाम जीवः प्रधानम् उभयमपि शरीरम् कारणावस्थायां सूक्ष्मं शरीरं कार्यावस्थायां स्थूलं शरीरम् शरीरी तु परं ब्रह्म कारणावस्थायामपि तदेव शरीरी कार्यावस्थायामपि तदेव परं ब्रह्म शरीरी। तर्हि परं ब्रह्म शरीरभूतात् निरतिशयानन्दस्वभावतया यो विभागः उक्तः। शरीरं यद्वर्तते तस्मात् शरीरी परं ब्रह्म भिन्नः। कुतः?
परे ब्रह्मणि निरतिशयानन्दः वर्तते, हेय प्रत्यनीकतापि वर्तते। शरीरी कारणावस्थायां कार्यावस्थायामपि परमपुरुषः परं ब्रह्म नारायणः सः निरस्त निखिल दोषगन्धः समस्त कल्याण गुणाकरः निरतिशय आनन्दयुक्तः। निरतिशय आनन्दयुक्तत्वात् तस्मिन् परमपुरुषे एतस्मात् जीवात् शरीरात् अचेतनात् शरीरात् भेदः, अतः विभागः इति उच्यते खलु। परं ब्रह्म निरतिशय आनन्दयुक्तं, तादृश निरतिशय आनन्दयुक्तता जीवे नास्ति, निरतिशय आनन्दयुक्तता अचेतने सर्वथा नास्ति। अतः इदं परं ब्रह्म एताभ्यां द्वाभ्यां शरीररूपेण विद्यमानाभ्यां चिदचिद्भ्यां भिन्नं परं ब्रह्म, कारणावस्थायामपि भिन्नं कार्यावस्थायामपि भिन्नं। विभागः उक्तः, किं सः विभागः संभवति उत न इति संशयः। न संभवति इति पूर्वः पक्षः। कुतः? परं ब्रह्म विभक्तमिति वदन्ति, परन्तु शरीरेण सह सम्बद्धमेव भवति खलु। शरीरं विहाय शरीरी तु न भवति। शरीरी इति चेत् शरीरसम्बद्धमेव स्यात्, तत्कारणावस्थायां वा भवतु कार्यावस्थायां वा भवतु। यदि शरीरसम्बन्धः तत्कृते अस्ति तर्हि शरीरगत दोष सम्बन्धः भोक्तृत्व सम्बन्धः शरीरिणी भवत्येव खलु। अहं शरीरी जीवः एतस्मिन् शरीरे अस्मि, अन्यथा अहं शरीरी इत्येवं रूपेण न भवामि। मत्कृते यावत्पर्यन्तम् एतस्य शरीरस्य सम्बन्धः भवति तावत्पर्यन्तं मत्कृते भोगः अस्त्येव। शरीरसम्बन्धकृतभोगः, सुखदुःखभोगः। यदा च शरीरं विसृष्टं भवति तदानीं सुखदुःखभोगः नास्ति। पुनः शरीरान्तरप्राप्तिर्भवति चेदेव मत्कृते सुखदुःखभोगः, तावत्पर्यन्तं नास्त्येव। यतोहि शरीरमेव खलु भोगसाधनं। भोगस्य कृते आश्रयस्थानं तदेव। आश्रयस्थानमेव नास्ति चेत् कथं भुङ्क्ते? तदर्थमेव खलु परमात्मा एनं जीवं शरीरेण सह योजयति, स्थूलं करोति, प्रपञ्चे निवेशयति, अन्यथा सूक्ष्मरूपेणैव स्यात् सः। विना शरीरसम्बन्धः सुखदुःखभोगः नास्ति। श्रुतिरपि वक्ति प्रमाणरूपेण दर्शयन्ति। न वै अशरीरस्य प्रिया प्रिये स्पृशतः, न वै सशरीरस्य प्रिया, न वै सशरीरस्य सतः प्रिया प्रिययोः अपहतिरस्ति। प्रियम् अप्रियं सुखं दुःखं तयोः अपहतिः विनाशः सशरीरस्य कथमपि न भवति। सः भुङ्क्ते एव। अशरीरं वा वसन्तं प्रिया प्रिये स्पृशत न स्पृशतः। शरीररहितः भवति चेत् तत्कृते प्रिये अप्रिय अप्रिये सुखदुःखे न स्पृशतः इति श्रुतिरपि वक्ति। अतः यदि सशरीरः इत्येवं रूपेण भवति, परमपुरुषः शरीरेण सहैव वर्तते, शरीरसम्बन्धः अस्ति, तर्हि सुखदुःखयोः भोगः कथमपि विसृष्टः न भवति। परन्तु भवान् वदति निरतिशय आनन्दयुक्तः, अतः तत्कृते विभागः इति। अतः विभागो न भवितुमर्हति खलु। अतः आशङ्का आगता। किमिति? किं
जीव परमात्मनोः शरीर शरीरिणोः विभागः संभवति उत न इति। राद्धान्तस्तु स्यादेव विभागः जीवात् शरीरात् परमपुरुषस्य परमात्मनः विभागः स्यादेव। कुतः? परमात्मा शरीरी कारणावस्थायां कार्यावस्थायामपि कर्मवश्यः नास्ति। सुखदुःखयोः भोगः शरीरसम्बन्धेन न भवति, कर्मसम्बन्धेन भवति। यावत्पर्यन्तं शरीरसम्बन्धेन सुखदुःखयोः भोगः इत्येवं रूपेण चिन्त्यते तावत्पर्यन्तमेव एतादृशी विप्रतिपत्तिः। कर्मवशता भवति चेत् सुखदुःखयोः भोगः। परमपुरुषः मया सहैव मदन्तर्यामि रूपेण जीवेन मया सहैव अत्र वर्तते, तथापि तत्कृते शरीरसम्बन्धकृत भोगो नास्ति, यतो हि तत्कृते कर्मवश्यता नास्ति। अहं तु कर्मवशः, अतः अहं एतस्मिन् शरीरे विद्यमानः सन् सुखदुःखे भुनज्मि। अतः सुखदुःखयोः भोगः कर्माधारितः, न तु शरीरकृतः। शरीरम् इत्याकारकं तत्तादृश सुखदुःखयोः भोगार्थम् एकम् आश्रयस्थानम्। आश्रयस्थानं विहाय तस्य भोगो न, इन्द्रियादिकमपि नास्ति चेदपि भोगो न भवति। इन्द्रियसम्बन्धः भवेत्, शरीर इन्द्रियसम्बन्धः इत्याकारकः शरीराधारेण भवेत्, तदानीमेव सुखदुःखयोः भोगः सम्भवति। अतः परस्य अकर्मवश्यत्वात् जीवात् शरीरात् विभागः सम्भवत्येव, भेदः सम्भवत्येव, स्यादेव विभागः इत्यर्थः। अर्थात् न शरीरत्वप्रयुक्तः सुखदुःखभोगः, शरीरत्वप्रयुक्तः सुखदुःखभोगः नास्ति, कर्मवश्यत्वप्रयुक्तः सुखदुःखभोगः। कथम् इति चेत् कर्मवश्यत्वम् आयाति, शास्त्रवश्यता एतत् कृते अस्ति। शास्त्रम् अतिवर्तते, अतः सुखदुःखयोः भोगः। शास्त्रम् अतिवर्तते, अतः दुःखं भुङ्क्ते। यथा भवता उक्तम्, एकादशी रूपस्य व्रतरूपस्य शास्त्रस्य अतिवृत्तिः अभवत्, अतः व्याधिना संलग्नः इति। एवं रूपेण शास्त्रस्य अतिवृत्त्या एव तत्र सुखदुःखभोगः इत्याकारकः आयाति। कथं ज्ञायते? स एकधा भवति, त्रिधा भवति, पञ्चधा। मुक्तः मोक्षं गत्वा सशरीरः एव तत्र भवति, दिव्यशरीरः एव भवति। शरीरसम्बन्धो अस्ति, यतः सुखदुःखभोगः अस्ति इति वक्तुं शक्यते वा? कर्मवश्यता एव नास्ति तत्कृते, तत्र शरीरसम्बन्धो अस्ति चेदपि न कर्म परवशः। अतः स्वयम् एकशरीरः, द्विशरीरः, बहुशरीरः अपि भूत्वा भगवतः कैङ्कर्यादिकं करोति। तदेव चन्द्राल् कुडयाम् इरुन्दाल् सिंहासनमायम् इत्यादि रूपेण उच्यमानम्। परमपुरुषस्य परमात्मनः बहुविध कैङ्कर्यादिकम्। यदि एषः मुक्तः तत्र गत्वा भगवतः कुसुमरूपतां, मालारूपतां, आयुधरूपतां, अङ्गरूपतां, पुष्परूपतां, धूपरूपतां, धूपस्य परस्तात् उत्पन्न धूमरूपतामपि अवाप्य परमपुरुषस्य कैङ्कर्यं करोति, आलिङ्गनादिकं करोति, अनुभुङ्क्ते। एकधा भवति, द्विधा भवति, पञ्चधा, बहुविधेनापि भूत्वा स्वयम् एक एव बहुस्वरूपमपि बहुशरीरादिकमपि अवाप्य परमपुरुषस्य भोगं भुङ्क्ते, अनुभवं करोति मुक्तः।
सशरीरः तत्र भवति इति कृत्वा दिव्यं शरीरं प्राप्तवान् शरीरसम्बन्धो अस्ति अतः सुखदुःखादिभोगः तत्र भवति इति वक्तुं शक्यते वा? मुक्तस्यापि सशरीरस्य मुक्तः सः, परन्तु तत्कृते शास्त्रवश्यता अस्ति। अशास्त्रवश्यतया निरस्तनिखिलदुःखत्वदर्शनात् शास्त्रवश्यता नास्ति। अत्र विद्यमानस्य कृते एव शास्त्रवश्यता, तत्र विद्यमानस्य कृते शास्त्रवश्यता नास्ति। अतः तत्कृते दुःखम् इत्याकारकं सम्बद्धमेव न भवति। निरस्त सकलदुःखत्वं तत्कृते दृश्यते। शरीरसम्बन्धो अस्ति चेत् शरीरसम्बन्धेन तत्कृतेपि दुःखं स्यात्, तत्तु न भवत्येव। कथं? तत्तु दिव्यं शरीरं खलु, अत्र तु बद्धं शरीरम्, अतः भेदो अस्ति इत्येवं रूपेण चिन्तयति चेत् तत्कृते अपि अपरम् एकम् उदाहरणं दर्शयति। लोके पश्यन्तु, राजा अस्ति, सोऽपि सशरीरः। यद् राजा सशरीरः, यद् राजशासनवश्यतां शरीरिणां तच्छासन अतिवृत्तिनिमित्तदुःखान्वयः। यद् राजशासनेन विद्यमानानाम् अस्माकं प्रजानां कृते तच्छासन अतिवृत्तिः भवति चेत् तदानीम् अस्मत्कृते दुःखम्। सोऽपि राजापि सशरीरः एव, परन्तु तत्कृते शासनात् अतिवृत्तित्वम् अस्ति। तत्कृते शासकः यो वर्तते तत्कृते शासनं न भवति। राजप्रभुत्वं तादृशमेव खलु। अतः तद् यथा सशरीरस्यापि प्रकारान्तरेण साधर्म्येऽपि सोऽपि सशरीरः, एषः प्रजापि सशरीरः एव, प्रजाविशेषः अपि, तथापि स्वशासन अवश्यतया स्वकीयमेव शासनम्, अतः तस्मात् शासनात् सः वश्यो न भवति। अतः न तदतिवृत्तिकृतदुःखान्वयः। शासनस्य अतिवृत्तिं करोति चेदपि तत्कृते दुःखस्य अन्वयः न भवति। प्रजाप्रभुत्वे एव एतादृशः क्लेशः भवति। राजशासने तु तस्य अतिवृत्तावपि तत्कृते शरीरदुःखादिकं तु न भवत्येव। कुतः? शासन अतिवर्तित्वादित्यर्थः, अशास्त्रवश्यत्वादित्यर्थः। अतः विभागः वैलक्षण्यं जीवपरयोः अस्त्येव सशरीरिणोरपि। जीवः सशरीरः, तथापि तत्कृते जीव अनुभूत भोगसम्बन्धात् दुःखसम्बन्धात् तत्कृते दुःखम् इत्याकारकं कथमपि भवितुं नार्हति। विभागः अस्त्येव इति। अविभागश्चेत् भोक्त्रापत्तेरविभागश्चेत् स्याल्लोकवत् इति एकसूत्रात्मकमिदं भोक्त्रापत्यधिकरणं सम्पूर्णम्। श्रीमते रामानुजाय नमः। तदग्रे आरम्भणाधिकरणं तदग्रिमे वर्गे आलोकयामः।